कथायाह नाम भयग्रस्थः अहम् माधवी एकः ग्रामः तत्र रामः इति एकः युवकः आसीत् सः बाल्यतः एव अतिव भीरुः इदानीं सः षोडशवर्षीयः तथापि तस्यभीरु स्वभावः न अपगतः सः सर्वदा किमपि किमपि चिन्तनं भयम् स्म तर संपत्ति जो तर पिताजितापत्ति किचि तस्य कि पिता वा माता सह अनाथ भयपीड़िता सह एक ग्रामा बहुत विद्यमानस्य से तटाक तीरे उपाष्ट आसी तदा एकः चोरः भूस्वामिनः चतुर्वर्षीयं पुत्रम् अपहृत्य तत्र शीघ्रं शीघ्रं गच्छति स्म रुदन्तं बालं ताडयन् सः बलात्कारेण तं नयति स्म भयग्रस्तः चेदपि रामः दृढः बलवान् च आसीत् सः धावन् गत्वा चोरं गृहीतवान् तथा तस्य मस्तकं नमयित्वा सम्यक् ताडितवान् रामस्य शरीरशक्तिं दृष्ट्वा भीतः चोरः बालं तथैव त्यक्त्वा शीघ्रं पलायितवान् रामः बालं गृहीत्वा भूस्वामिनः समीपं गतवान् तथा सर्वं वृत्तान्तं निवेदितवान् तावत्पर्यन्तं स्वपुत्रस्य अपहरणविषयं भूस्वामी न जानाति स्म बालः कुत्रचित् क्रीडन् अस्ति इति सः भावयन् आसीत् अतः सः रामस्य विषये सन्तुष्टः जातः स्वभृत्यान् किञ्चित् निन्दित्वा रामाय एकं सुवर्णनानकं बहुमानरूपेण दत्तवान् तेन नाणकेन किं करणीयम् इति रामस्य मनसि समस्या उत्पन्ना किञ्चित् कालपर्यन्तं किमपि चिन्तयित्वा अनन्तरं सः तटाकस्य तीरे एकत्र खनित्वा तत्र नाणकं स्थापितवान् तस्य उपरि अभिज्ञानार्थम् एकं सस्यम् आरोपितवान् कानिचन दिनानि अतीतानि अनन्तरं तस्य देशस्य महाराजः देशसञ्चारं कुर्वन् रामस्य ग्रामं समागतवान् ग्रामाधिकारी महाराजस्य सेवां कर्तुं रामं नियोजितवान् रामस्य श्रद्धापूर्वकसेवया महाराजः सुप्रीतः अभवत् रामस्य सर्वकार्याणि अपि तस्य प्रियाणि जातानि महाराजः रामं दृष्ट्वा भवतः सेवया प्रीतः अस्मि भवान् यत् इच्छति तत् पृच्छतु ददामि इति उक्तवान् रामः विनयेन महाप्रभो अहं किमपि न जानामि मम मनः सर्वदा कयाचित् चिन्तया भयग्रस्तम् एव भवति

అస్ ప్రపంచే సర్వు ప్రాణీ మనుష్యజన్మ అత్యుత్తమం తాదృశన మనుష్య సర్వ ఆనందాళ యాపనీయ అతీత రాజా ఉత్తవాన్ రామ కిచిత్వ్ ప్రభో ఏక విషయ అని

महाराजस्य वचनानि श्रुत्वा रामस्य महान् उत्साहः सञ्जातः महाराजेन सह राजधानीं गत्वा किञ्चित् कालं तत्र स्थित्वा सन्तोषः प्राप्तव्यः इति सः आलोचितवान् तदा सहसा तस्य सुवर्णनानकस्य स्मरणम् अभवत् राजधान्यां तस्य आवश्यकता भवेत् इति चिन्तयित्वा ग्रामात् बहिः तटाकस्य तीरे गुप्तरूपेण निक्षिप्तं सुवर्णनानकम् आनेतुं तत्र गतवान् किन्तु तत्र अभिज्ञानार्थम् आरोपितं सस्यं न दृष्टं केनापि पशुना तत् खादितम् आसीत् अतः सुवर्णनानकस्य स्थानं ज्ञातुं सः असमर्थः जातः सः बहुत्र खनित्वा अन्विष्टवान् अन किन्तु कुत्रापि सुवर्णनानकं न लब्धं तदा सः अतीव दुःखितः अभवत् तावत्पर्यन्तं सः उत्साहपूर्णः आसीत् හිතු ඉදානීම් පුනහ භයේන ඒව නිර්මිතහ විග්‍රහහයිවිජාත. තස්ය කාන්තිහිීනම් මුखම් දृෂ්ටවා මහාරාජහ කම් බෝහ, ග්‍රාමුම්තයක්වා ගන්තුම් දුකම් භැවතිවා ඉති ප්‍රृෂ්ටවන්. තथාකිමපි නාප්‍රभෝ මයාකින්චිද්ධනම් සංග්‍රහිීත මාසිීත්, තත්සරවම් තටාකස්යතීරේ නික්ෂිප්ත. ඉදානීම් රාජධානී ගමන සමයේ තදපී නීත්‍යමිති චින්ත ත්ව තදර් අන්විෂ්ටවන්.

तस्य वचनश्रुत्वा आश्चर्यचकितः महाराजः धनार्थं भवान् एतावत् दुःखं अनुभवति भवता तत्रकीय धनं निक्षिप्तमासीत् इति पृष्टवान् एकमेव सुवर्णनानकं इति वक्तुं प्रवृत्तः रामः तथाना उक्त्वा तुष्णीमभवत् तथा वदामि चेत् अल्पस्य कृते एतावति चिन्तावा इति महाराजः परिहासं कुर्यात् तदपेक्षया अधिकं धनं नष्टमित्येव वक्तव्यम् इति चिन्तयित्वा रामः महाप्रभो महा शतं सुवर्णनानकानि इति उक्तवान् महाराजः दयया भवतु चिन्ता मास्तु भूम्याः अधोभागे सुवर्णं यत्र कुत्रापि अस्तु तस्य स्थानं ज्ञातुम् अहं समर्थः अस्मि वयं सायङ्काले तटाकस्य तीरं गच्छामः इति उक्तवान् महाराजस्य वचनं श्रुत्वा रामः आनन्दितः जातः अनन्तरं राजा तटाकस्य तीरे एकत्र शतसुवर्णनानकानि गुप्तरूपेण स्थापयित्वा आगच्छतु इति सूचयित्वा एकं भृत्यं प्रेषितवान् सायङ्काले महाराजः रामेण सह तटाकसमीपं गतवान् अनन्तरं तीरप्रदेशे तत्र तत्र अन्वेषस्य नटनं कृत्वा अन्ते एकं स्थानं प्रदर्श्य अत्र खनतु इति उक्तवान् रामः तथैव कृतवान् तत्र शतसुवर्ण नानकानि आसन गणनां करोतु भोः इति महाराजः उक्तवान् शतसुवर्ण नानकानि दृष्ट्वा रामः पूर्वपेक्षया अपि अधिकतया भयग्रस्तः जातः तं दृष्ट्वा महाराजः आश्चर्येण किमिदं भोः धनं प्राप्य भवतः सन्तोषः न भवति वा पुनः किमर्थम् एतद् भयम् इति पृष्टवान् रामः महाराजस्य पादयोः उपरि पतित्वा तं नमस्कृत्य

इति उक्तवान महाराजः एत धनम अहं न इच्छामि प्रभो एकस्य एव नानकस्य नाशेना अह मेतावत् दुःखमन भवामि एवम हि सतिशतकानां नाशेना तस्य किय दुःखं भवेत् परधनम अहं सर्वथा न इच्छामि प्रभो इति दृढस्वरेण रामः उक्तवान रामस्य सद्बुद्धिं दृष्ट्वा महाराजस्य महान् संतोषः जातः सः हसन् रामा धනම් මම ඒव भावतःकृते हा हाම් ඒवा तत्रस्थापितතवान इति युक्तवान ඒवම් तरही महाना नुග්‍රहहाकृताहा आहाම් संतण स्वी करරोंමमी प्र්‍රभ इति युक्तवा राමहातस्वीकृतवान राමहा भवान गुणवान अस्ति विश्්वा सपात्रमचा ममा आस्थाන ఉන්නत ुद्यගම් भावतेੇ दास्यामी. भवतः जीवने कदापि भयस्य अथा न सै तथा क्या भाव सतोषेण जीवत मम अभिलाष्टवा महाराज तथा अस्त प्रभो रामः। राम रामस्य मुखे किंचित सतोष चिह्नमें ना आसी पूर्वापेक्ष अयम त्र दृश्य स्म महाराजः इदानीमपि भवान् भयं किमर्थं न त्यक्तवान् इति तं पृष्टवान् रामः हा, शुष्कहासं प्रकटयन् प्रभो नूतनस्य भयस्य कुत्र अस्ति अवकाशः पूर्वतनभयम् एव न परिहृतम् एतस्मिन् जन्मनि मम सुवर्णनानकं न लभ्यते इति प्रतिभाति अत्र एव अहं वसामि चेत् प्रतिदिनं तटाकस्य तीरे तस्य अन्वेषणं कर्तुं शक्न्याम् इति उक्तवान् रामस्य भयस्वभावः जन्मजातः स कथञ्चिदपि अपरिहार्यः एव इति महाराज ज्ञातवान्